श्री आदिनाथाय नमः। पत्तामरप्रणतमौलिमणिप्रभाणामुद्योत्तकं दलितपापतमोवितानं सम्यक् प्रणम्य जिनपादयोगं युगाद वालम्बनं भवजलेपततां जनानां यः संस्कृतः सकलवाङ्मयतत्त्वबोधातुतभूतबुद्धिपटुभिः सुरलोकनाथैः स्तोतिर्जगत्कृतयचित्तहरैरुदारे स्तोषैकिलाहमपि तं प्रथमं जिनेन्द्रं बुद्ध्या विनापि भूतार्जितपादपीठस्तोत्यं समोदितमतिर्विगतत्रपोहम् बालं विहाय जलसंस्थितमिन्दुबिम्बं मन्यः क इच्छति जनः सहसा ग्रहीतुं वक्तुं गुणानुगुणसमुद्रशशाङ्ककान्तान् कस्तीक्षमः सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकाल्पवनोत्ततिनक्रचक्रं को वा तरितुमलमम्बुनिदिम्बुजाभ्यां सोऽहं तथापि तव भक्तिवशान् मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवर्तः प्रत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रं नाभेति किं निजशिशोः परिपालनार्थम् अल्पशतं शुतिवतां परिहासधाम तद्भक्तिरिव मुखरीकुरुतेत्फलान् मां यत् कोकिलः किलमधो मधुरं विरोति तच्चारुच्युतकलिकानिकरैकहेतुः यत्संस्थवेन भवसन्ततिसन्निबद्धं पापं क्षणाक्षयमुपैति शरीरभाजाम् आक्रान्त्यलोकमलिनीलमशेषमाशु सूर्यांशुभिन्नमिव शार्वरमन्धकारं मतिवेति नाति तव संस्तवनं मयेद् मारभ्यते तनुधियापि तव प्रभावात् चैतो हरिषति सतां नलिनी दलेषु मुक्ताफलतिथिमुपैति ननुत्तबिन्दुः आस्तां तवस्तवनमस्तसमस्तदोषं प्रतिसङ्कथापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणः कुरुतय प्रभैव पद्माकरेषु जलजानि विकाशभाञ्जी नात्यद्भुतं भुवनभूषणभूतनाथ भूतेर्गुणैर्भुवि भवन्तमभिश्रुवन्तः तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याशतं य इह नात्मसमं करोति पुष्पमा भवन्ति मन्येष्वलोकनीयं नान्यत्र तोषमपयाति जनस्य चक्षुः पित्वा पयः शशिकर्तति दुग्धसिन्धुः क्षारं जलनिधेर्षितुं क इच्छित विभुशान्तरागरुजिगीह परमाणुवत्सं निर्मापितस्त्रिभुवनैकललामभूत् तावन्त एव खलु ते प्रणवः पृथिव्यां यत्ते समानमपरं न हि रूपमस्ति वक्त्रं पते सुरनरोरगनेत्रहारे निःशेषनिर्जितजगत्त्रितयोपमानं बिम्बं कलङ्कमलिनं क्वनिशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पं सम्पूर्णमण्डलशशाङ्ककलाकलाप शुभ्रागुणस्त्रिभुवनं तव लङ्घयन्ति ईशं श्रुतास्ति जगदीश्वरनाथमेकं कस्तानि वारयति सञ्चरतो यथेष्टं चित्रं किमत्र यतिदशाङ्गनाभिर्निप्तं मनागपि मनो न विकारमार्गम् कल्पान्तिकाल मरुता चलिताचलेन किं मन्दराधशिखरं चलितं कदाचित् निर्धूमवर्तिरपवर्जित तैलपूरः कृत्स्नं जगत्रमिदं प्रकटीकरोषि गम्यो न जातमरुतां चलिताचलानां दीपोपरस्त्वमसि नाथ जगत्प्रकाशः नास्तं कदाचिदुपयासिनराहो गम्यः स्पष्टीकरोषि सहसायुगपज्जगन्ति नाभोदरोत्तरनिरुद्धमहाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके नित्योदयं दलितमोहमहान्धकारं गम्यं निरावदनस्य न वारिदानां विभ्राजते तव मुखाब्जमनल्पकान्ते विद्योतय जगत्पूर्वशशाङ्कबिम्बं किं सर्वरीषु शशिनाहं बिभस्वता वा युष्मन्मुखेन्दुदलितेषु तमश्रुनाथ निष्पन्नशालि वनशालिनि जीवलोके कार्यं किय जलधरैर्जलभारणं रेह ज्ञानं यथा त्वयि भाति कृतावकाशं नैवं तथा हरिहरादिषु नायकेषु तेजः स्फुरन्मणेषु याति यथा महत्त्वं नैवं तु काचि शकले किरणाकुलेऽपि मन्दीवरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेति किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनोहरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं त्वदुपमं जननी प्रसूता सर्वादिशो दददिभानि सहस्ररश्मिं प्राचेव दिग्जनयते स्फुरदंशुजालं त्वामामनन्ति मुनयः परमं पुमांस मादित्यवर्णममलं तमसः परस्तात् त्वामेव सम्यक् बलभ्य जयन्ति मृत्युं नान्यः शिवः शिवपदस्य मुनीन्द्रपन्थः त्वामाव्ययं विदुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुं योगेश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्धस्तु मे विबुधाचितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात् धातासि धीर्षिदुमार्गविधिर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमस्ते भुवनातिहराय नाथ तुभ्यं नमः शीततलामलभूषणाय तुभ्यं नमस्ते जगतः परमेश्वराय तुभ्यं नमो जिनभवोदतिशोषणाय को विस्मयोऽत्र यदि नाम गुणैर्विशेषैस्त्वं संश्रितो निर्वकाशतया मुनीश दोषैरुपात विविधाश्रयजातगर्वैः स्वप्नान्तरेऽपि न
कदाचिदपेक्षितोऽसि उच्चैरशोकतरुसंश्रितमन्मयोगमाभातिरुपममलं भवतो नितान्तं स्पष्टोल्लसत्किरणमस्ततमो वितानं बिम्बं रवेरिवपयोदर पार्श्ववर्ती सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपोहगणकावदातं बिम्बं वियद्विरसादंशूलता वितानं तुङ्गोदयादृशिरसीव सहस्ररश्मिः कुन्दावतातचलचामरचारुशोभं विभ्राजते तव वपोहकलदोत्तकान्तम् उद्यच्च शङ्खशुचिनिर्जरवारिधारमुच्चैस्तटं सुरगिरिरिव शातकोपं छत्रत्रयं तव विभाति शशाङ्ककान्तमुच्चैः स्थगितबाणोकरप्रतापं मुक्ताफलप्रकरजालविवृद्धशोभं प्रख्यापयत्रि जगतः परमेश्वरत्वं गम्भीरतारलभपूरितदिग्विभागसत्रैलोक्यलोकशुभसङ्गमभूति दक्ष सद्धर्मराज जयघोषणघोषकः सन् खेदुन्दुभैरध्वनति ते यशसः प्रवादी मंदार सुंदर नमेर सुपारिजात संतानकादि कुसुमोत्करवृष्टिरुद्धा गन्धोद्बिन्दु शुभमन्द मरुत्प्रपाता दिव्यादिवः पतति तेवत साम्प्रतिर्वा शुभत्प्रभा वलयभूरिविभा विपुस्ति लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति रोद्यत्ति वा करनिरन्तर भूरि संख्या दिप्त्याजयद्वयपि निशामपि सोमसौम्यां स्वर्गापवर्गगममार्गविमार्गणेश्वरः सद्धर्मत्वत् कथनैकपटुस्त्रिलोक्यः दिव्यध्वनिर्भवति देविशतार्थ सर्व भाषा स्वभाव परिणाम गुणैः प्रयोज्यः उन्निद्रहेम नवपङ्कज पूज्यकान्ति पर्युलसन्न कमयूखशिखाभिरामो पादोपदानि तव यत्र जिनेन्द्रदत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति इत्थं यथा तव विभूतिर्भुजनेन्द्रधर्मोपदेशन विदो न तथा परस्य यादृक्प्रभातेन कृतः प्रहतान्धकारा तादृक्कृतो ग्रहणस्य विकाशिनोऽपि च्युतन्मदाविलविलोलकपोलमूलमत्तभ्रमदभ्रमरनादविवृत्तकोपम् ऐरावताभमिमभूतमापतन्तं दृष्ट्वा वयं भवतिनो भवदाश्रितानां भिन्नेव कुम्भगलध्वजलशोणिताक्तमुक्ताफलप्रकरभूषितभूमिभागः बद्धक्रमः क्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचलसंश्रितं ते कल्पान्तिकाल्पवनोत्तव हि कल्पं दावानलं ज्वलितमोज्ज्वलमोत्स्फुलिङ्गम् विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नाम कीर्तनजलं शमयत्विशेषं तीक्ष्णं समधिकोकिलकण्ठनीलं क्रोद्धोत्ततं फणिनमो फणमापतन्तम् आक्रामति क्रमयुगैन निरस्तशङ्कस् त्वन्नाम नागतमनीरदयस्य पुंसः अलगतरङ्गगजगर्जितभीमनाद माजोबलं बलवतामपि भूपतीनाम् उद्यत्ति वा कर्मयोगशिखा पवित्रं त्वत्कीर्तनार्थम् इवाशुभदामुपैति कुन्ताग्रब्रह्मगजशोणितवारिवाह वेगावतारकरणातुरयोधभीमे युद्धे जयं विजितदुर्जय जय पक्षास्त्वदपादपङ्कजवनाश्रयणो लभन्ते अम्बोनिदुःखपितभीषणनकृचक्रपाठीनपीठभयदोर्बलवाण्डवाग्नौ रङ्गतरङ्गशिखरस्थितियानपात्रास्त्रासं विहाय भवतः स्मरणात् व्रजन्ति उद्भूतभीषणजलोदरभारभुग्ना शोच्यां दशामुखगताश्चित्तजीविताशाः त्वद्पादपङ्कजरजो मृततिक्तदेहा मर्त्या भवन्ति मकर ध्वजतुल्यरूपाः आपातकण्ठमुरशङ्कलिविस्थिताङ्गा गाढम्बरनिगडकोटिनिकृष्टजङ्गाः त्वन्नाम मन्त्रमनिशं मनुजाः स्मरन्तः सद्यः स्वयं विगतबन्धभया भवन्ति मत्तदिपिण्डमभिराजितवानिलाहि सङ्ग्रामवारिधिमहोदरबन्धनोत्थं तस्याशुनाशमुपयाति भयं भियेव यस्तावकं स्तवमीममतिमानधीते स्तोत्रस्त्रजं तव जिनेन्द्रगुणैर्निबद्धा भक्त्या मया रुचिरवर्णविचित्रपुष्पं तत्तेजनो य इह कण्टकतामजस्रं तं मानतुङ्गमवशासमुपैति लक्ष्मीः तं मानतुङ्गमवशासमुपैति लक्ष्मीः तं मानतुङ्गमवशासमुपैति लक्ष्मीः